सर्वेभ्यः नमो नमः। अद्यतनविषयः अस्ति उच्चरक्तचाप। वैद्यथ्रू भवतः चिकित्सालये बहवः रोगिणः आगच्छन्ति। आधुनिकपद्धत्या का स्थितिः? जिज्ञासा महोदये, आधुनिक औषधे वयं रक्तचापं शीघ्रं नियन्त्रयामः। एतत् अनिवार्यम् अस्ति येन हृदयाघातः न भवेत्। किन्तु औषधं केवलं संख्या न्यूनीकरोति, रोगं न नाशयति। सत्यं प्रोक्तम् आयुर्वेदे वयम् अस्य रोगस्य नाम रक्तगतवात इति वदामः। अत्र वयं सर्पगन्धा तथा अर्जुनत्वक् औषधानां प्रयोगं कुर्मः। एतानि औषधानि हृदयस्य मांसपेशीः प्रबला कुर्वन्ति, न तु केवलं रक्तचापं न्यूनीकुर्वन्ति। कानन केवलम् औषधं न पर्याप्तं। मया दृष्टं यत् लवणस्य अधिक्यं रक्तचापं वर्धयति। आयुर्वेदे अपि मिताहारस्य महत्त्वं वर्णितम् अस्ति खलु? आम् हप्सा महोदये, आहारः महाभेषजमुच्यते। यदि आहारः शुद्धः नास्ति तर्हि औषधं निष्फलम्। अस्माकं लवणवर्जनं तथा धान्यसेवनं भवत्याः विज्ञानेन सह मिलति। क्षम्यताम्, अहं किञ्चित् वक्तुम् इच्छामि। उच्चरक्तचापस्य मुख्यकारणं तनावः अस्ति। किमर्थं वयं मानसस्वास्थ्यं विस्मरामः? सत्यं धैर्याक्षी, भवान् किं सूचयति? आयुर्वेदे शिरोधारा तथा प्राणायाम तनावाय अतीव प्रभावकारिणो स्तः। यदा मनः शान्तं भवति तदा रक्तचापः स्वतः एव न्यूनः भवति। अहो, अद्य अहम् अनुभवामि यत् यदि पचापि मिलित्वा कार्यं कुर्मः, मम औषधं, काननायाः अर्जुनारिष्टं, हप्सायाः आहारयोजना, धैर्याक्ष्याः योगाभ्यास, जिज्ञासायाः नियमितपरीक्षणं च, तर्हि रोगी पूर्णतः स्वस्थः भविष्यति। एतदेव आधुनिकयुगस्य आवश्यकता अस्ति। एकीकृतचिकित्सा आयुर्वेद आधुनिकविज्ञानेन सह मिलित्वा मानवकल्याणं करोति।